ओम श्री उपदेश पंचकम् वेदो नित्यमधीयताम् तदुदितं कर्मस्वनुष्ठीयताम् तेनेशस्य विधीयतामपचितिः काम्ये मतिस्त्यज्यताम् पापौघः परिधूयताम् भवसुखे दोषोऽनुसन्धीयता मात्मेच्छाभ्यवसीयताम् निजगृहात् तूर्णम् विनिर्गम्यताम् सङ्गः सत्सु विधीयताम् भगवतो भक्तिर्दृढाधीयताम् शान्त्यादिः परिचीयताम् दृढतरम् कर्माशु सन्त्यज्यताम् सद्विद्वानुपसृप्यताम् प्रतिदिनम् तत्पादुका सेव्यताम् ब्रह्मैकाक्षरमर्थ्यताम् श्रुतिशिरो वाक्यम् समाकर्ण्यताम् वाक्यार्थश्च विचार्यताम् श्रुतिशिरः पक्षः समाश्रीयताम् दुस्तर्गात् सुविरम्यताम् श्रुतिमतस्तर्कोऽनुसन्धीयताम् ब्रह्मास्मीति विभाव्यताम् अहरहर्गर्भः परित्यज्यताम् देहोऽहम् मतिरुज्यताम् बुधजनैर्वादः परित्यज्यताम् क्षुद्व्याधिश्च चिकित्स्यताम् प्रतिदिनम् भिक्षौषधम् भुज्यताम् स्वाद्वन्नम् न तु याच्यताम् विधिवशात् प्राप्तेन सन्तुष्यताम् शीतोष्णादिविषह्यताम् न तु वृथा वाक्यम् समुच्चार्यता मौदासीन्यमभीप्स्यताम् जनगृपा नैष्ठुर्यमुत्सृज्यताम् एकान्ते सुखमास्यताम् परतरे चेतः समाधीयताम् पूर्णात्मा सुसमीक्ष्यताम् जगदिदम् तद्वाधितम् दृश्यताम् प्राक्कर्म प्रविलाप्यताम् चितिफलान्नाप्युत्तरैः श्लिष्यताम् प्रारब्धम् त्विह भुज्यतामथ परब्रह्मात्मना स्थीयताम् इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतकृतौ उपदेशपञ्चकम् सम्पूर्णम् हरिः ॐ तत्सत् ॐ